श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डं षट्पञ्चाशः सर्गः प्रातरग्रे प्रस्थितास्ते वनरामणीयकेन मोदमानाश्चित्रकूटं प्राप्य वाल्मीक्याश्रमं प्राविशन् वाल्मीक्यनुज्ञया तद्वासमना रामो लक्ष्मणेन पर्णशालां निर्मापयामास कृतदेव यजनास्ते मुमुहूर्ते तां विवेशुः अतरात्याम्व्यतीयाताम् अवसुप्तमनन्तरं प्रबोधयामास शनैर्लक्ष्मणं लघुपुङ्गवः पुङ्गवः सौमित्रे शृणुवन्यानां वल्गुव्याहरतां स्वनं सम्प्रतिष्ठामहे कालः प्रस्थानस्य परन्तप प्रसुप्तस्तु ततो भ्रात्रात् समते प्रतिबोधितः जहौ निद्राञ्च नन्द्राञ्च प्रसक्तञ्च परिश्रमं तत उत्थाय ते सर्वे स्पृष्ट्वा नद्या शिवं जलं पन्तानमृषिभिर्जुष्टं चित्रकूटस्य तं ययुः ततः सम्प्रस्थितः काले रामः सौमित्रिणा सह सीतां कमलपत्राक्षीमिदं वचनमब्रवीत् आदिप्तानिव वैदेही सर्वतः पुष्पितान्नगान् स्वैः पुष्पैः किं शुकान् पश्य मालिनः शिशिरात्मजे पश्य बल्लातकान् बिल्वान् नरैरनुपसेवितान् फलपुष्पैरवत अवतान् नूनं शक्ष्याम जीवितुम् पश्य द्रोणप्रमाणानि लम्बमानानि लक्ष्मण मधूनि मधुकारीभिः संवृतानि नगे नगे एष क्रोशाति नत्यूहस्तं शिखी प्रतिकूजति रमणीये वनोद्देशे पुष्पसन्तरसङ्कटे मातङ्गयूतान् यूतानुसृतं पक्षिसङ्घानुनादितं चित्रकूटमिमं पश्य प्रवृद्धशिखरं गिरिं समभूमितले रम्ये द्रुमैर्बहुभिरावृते पुण्ये रंस्यामहे तात चित्रकूटस्य कानने ततस्तौ पादचारेण गच्छन्तौ सह सीतया रम्यमासे दतुः शैलं चित्रकूटं मनोरमम् तं तु पर्वतमासाद्य नानापक्षिगणायुतं बहुमूलफलं रम्यं सम्पन्नसरसोदकं मनोज्ञोऽयं गिरिः सौम्य नानाद्रुमलथायुतः बहुमूलफलो रम्य स्वाजीवः प्रतिभाति मे मुनयश्च महात्मानो वसन्त्यस्मिंश्चलोच्छये अयं वासो भवेत्तात वयमत्र वसेमहि इति सीता च रामश्च लक्ष्मणश्च कृताञ्जलिः अभिगम्याश्रमं सर्वे वाल्मीकि माभिवादयन् तान् महर्षिः प्रमुदित पूजयामास धर्मवित् आस्यतामिति चोवाच स्वागतं तं निवद्य च आस्यतामिति चोवाच स्वागतं तं निवेद्य च ततो ब्रवीन्महाबाहुर्लक्ष्मणं लक्ष्मणाग्रजः सन्निवेद्ययतान् यायमात्मानमृषये प्रभुः लक्ष्मणानयदारूणि दृढानि च वराणि च करुष्वा वसतं सौम्य वासे मेऽभिरतं मनः तस्य तद्वचनं श्रुत्वा सौमित्रिर्विविधान् द्रुमान् आजहार ततश्चक्रे पर्णशालम् अरिन्धमः तं निष्ठितां बद्धकटां दृष्ट्वा रामः सुदर्शिनां शुश्रूषमानमेकाग्रम् इदं वचनमब्रवीत् ऐनेयं मांससाहृत्य शालां यक्ष्यामहे वयं कर्तव्यं वास्तुशमनं सौमित्रे चिरजीविभिः मृगं हत्वा नय क्षिप्रं लक्ष्मणेह
शुभेक्षण कर्तव्यशस्त्रदृष्टो हि विधिर्धर्ममनुस्मर भ्रातुर्वचनमाज्ञाय लक्ष्मणः परवीरः चकार च यथोक्तं हि तं रामः पुनरब्रवीत् ऐनेयं श्रयमस्मैवच्छालां यक्ष्यामहे वयं त्वरसौम्यमुहूर्तोऽयं ध्रुवश्च दिवसो ह्ययं सलक्ष्मणः कृष्णमृगं हत्वा मेद्यं प्रतापवान् अत चिक्षेप सौमित्रिसमित्ते जातवेदसी तत्तु पक्वं समाज्ञाय निष्ठप्तं छिन्नशोणितं लक्ष्मण पुरुषव्याघ्रमथ राघवमब्रवीत् अयं सर्वसमस्ताङ्गः श्रुतकृष्णमृगो मया देवता देवसङ्काश यजस्वकुशलो ह्यसि रामस्नात्वा तु नियतो गुणवान् जपकोविदः सङ्ग्रहेण करोत् सर्वान् मन्त्रान् सत्रावसानिकान् इष्ट्वा देवगणान् सर्वान् विवेशावसतं शुचिः बभूव च मनोह्याह्लादो रामस्यामित तेजसः वैश्वदेव बलिं कृत्वा रौद्रं वैष्णवमेव च वास्तु संशमनीयानि मङ्गलानि प्रवर्तयन् जपं च न्यायतः कृत्वा स्नात्वा नद्यां यथा विधि पापसंशमनं रामश्चकार बलिमुत्तमम् वेदिस्थल विधानानि चैत्यान्यापयायतनानि च आश्रमद्यानुरूपाणि स्थापयामास राघवः वन्यैर्माल्यैः फलैर्मूलैः पक्वैर्मांसैर् यथाविधि अद्भिर् जपैश्च देवैर् देवोक्तैर् दर्पैश्च सममित्कुशैः तौ तर्पयित्वा भूतानि राघवौ सह सीतया तदा विविशतु शालां सुशुभां शुभलक्षणौ तां वृक्षपर्णच्छदनां मनोज्ञां यथा प्रदेशं सुकृतां निवाताम् वासाय सर्वे विविशुः समेता सभां यथा देवगणा सुधर्माम् अनेका नाना मृगपक्षिसङ्कुले विचित्रपुष्पस्तव तपकै द्रुमैर्युते वनोत्तमे व्यालमृगानुनादिते तदा विजह्लु सुसुकं जितेन्द्रियाः सुरम्यमासाद्य तु विचित्रकूटं नदीं च तां माल्यवतीं सुतीर्थाम् ननन्दहृष्टो मृगपक्षिजुष्टां जहौ च दुःखं पुरविप्रवासात् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे षट्पञ्चाशः सर्गः।